पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम् संस्कृतस्य प्रसाराय नैजं सर्वं ददाम्यहम् संस्कृतस्य सदा भक्तो वन्दे संस्कृतमातरम् संस्कृतस्य कृते जीवन् संस्कृतस्य कृते यजन् आत्मानमाहुतं मन्ये वन्दे संस्कृतमातरम् वन्दे संस्कृतमातरम्। श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः विभूतियोगः। श्लोक नंबर 11। तेषामेवानुकम्पार्थम् अहमज्ञानजं तमः नाशयाम्यात्मभावस्थः ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं शाश्वतं दिव्यम् आदिदेवमजं विभुम् आहुस्त्वां ऋषयः सर्वे देवर्षिर्नारदस्तथा असितो देवलो व्यासः स्वयं चैव ब्रवीषि मे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवान् दानवाः वयमेवात्मनात्मानं वेत्थत्वं पुरुषोत्तम भूतभावन भूतेश देवदेव जगत्पते। ॐ तत्सत्। श्रीकृष्णार्पणमस्तु। गुरुभ्यो नमः। धन्यवादः महोदय। महान् सन्तोषः। सर्वेषां स्वागतम्। वयम् इदानीं सन् प्रत्ययविषये पठन्तः स्मः। सन् एकः प्रत्ययः, आर्धधातुकप्रत्ययः। अत्र प्रत्ययद्वयमस्ति, सार्वधातुकप्रत्ययः, आर्धधातुकप्रत्ययः इति। सार्वधातुकप्रत्ययः लघुगणः, तिङ् एव सार्वधातुकप्रत्ययः, शेषः आर्धधातुकप्रत्ययः। एषः सन् एकः आर्धधातुकप्रत्ययः। किमर्थम् एकः प्रत्ययः सार्वधातुकप्रत्ययः वा अथवा आर्धधातुकप्रत्ययः वा इति ज्ञानं किमर्थम् आवश्यकम् इत्युक्ते एकसूत्रम् अस्ति। आर्धधातुकप्रत्ययविषये एकं सूत्रं, तद् इडागमविषये। बलादेः आर्धधातुकस्य इडागमः भवति इति। किन्तु सार्वधातुकप्रत्ययः भवति चेत् तत्र इडागमः विषयः नास्ति। अनन्तरम् अत्र आर्धधातुकप्रत्ययमध्ये अपि यद्यपि इडागमः वलादेः, तदपि वलादि भवति चेदेव वल् प्रत्याहारः, तत्र यकारं विना अन्य सर्वेषां व्यञ्जनानां ग्रहणं भवति वल् प्रत्याहारे। अतः आदि अक्षरं वल् भवितव्यम्। अत्र आर्धधातुकप्रत्ययस्य आदि अक्षरं, किन्तु तत्र आदेशकारणात् वल् न भवति चेत् तद् यद्यपि आर्धधातुकप्रत्ययः वलादि न भवति। उदाहरणार्थं नुल् मध्ये इण् एक इत् तस्य लोपः भवति, इल् इत् तस्य लोपः भवति, अवशिष्टः ऊ एव।
ऊ तो वल्लादिमध्ये अस्ति एव, किन्तु ऊ स्थाने अक इति आदेशः। यदा अक आदेशः भवति आ एव आदि अक्षरं भवति, अतः अत्र इडागमः न भवति। अस्तु, एतत् सर्वं व्याकरणविषयः। यदा कदापि अस्माकं भ्रमणं भवति चेत् किमर्थम् अत्र न अभवत् इति वयं ज्ञातुं शक्नुमः। तेन कारणेनैव अनियर् भवति चेत् तत्र इडागमः न भवति, तव्यत् भवति चेत् इडागमः भवति। सर्वं वयं किञ्चित् दृष्टवन्तः इति अहं चिन्तयामि। अस्तु, इदानीं सन् प्रत्ययविषये पठन्तः स्मः। किमर्थं सन् इति एकः प्रत्ययः? अत्र एकैककार्यं भवति। इदानीं प्रेरणकार्यं भवति चेत् पाणिनिः किम् उक्तवान् इति धातोः परे निच् इति एकः प्रत्ययं योजयतु, पुनः एक धातुप्राप्तिः भवति, तद् प्रेरणार्थे भवति, प्रेरयति इति अर्थे। अनन्तरं यदा नूतन धातुः मिलति, तस्मात् पुनः तिङ् योजयतु, क्रियापदं मिलति। कृत् प्रत्ययान् योजयति चेत् अत्र कृदन्ताः मिलन्ति। समानरीत्या अत्र सन् प्रत्यय योजनं किमर्थम् इत्युक्ते इच्छार्थे। पुनः पुनः एककार्यं किमपि कर्तुम् इच्छति चेत् तद् सः इच्छति, तस्मिन् स्थाने एतद् भवति। तत्शीलाः तेषां विषये वदति। अतः पाणिनिः किम् उक्तवान् इत्युक्ते सन् प्रत्ययं योजयतु। कुत्र योजयति? धातोः परे किं मिलति? पुनः एक नूतन धातुः मिलति, सन्नन्त धातुः मिलति। यदा धातुः मिलति पुनः तत्र तिङ् योजयति चेत् क्रियापदं मिलति, लकाराः मिलन्ति, लकाररूपाणि मिलन्ति। तदनन्तरं कृत् प्रत्ययान् योजयामः चेत् कृदन्ताः मिलन्ति। सर्वं भवति एव। अतः वयं किञ्चित् दृष्टवन्तः। अनन्तरं वयं गतवर्गे एकलेखं वयं पठन्तः स्मः। तत्र अवशिष्टविषयः अस्ति इति अहं चिन्तयामि। आम्, पट् पिपठिष तस्य रूपाणि, अनन्तरम् उदाहरणवाक्यानि वयं दृष्टवन्तः। तद् पुनः पाणिनिः किम् उक्तवान् इत्युक्ते धातु अस्ति, धातोः परे सन् प्रत्ययं योजयामः। सन् प्रत्ययमध्ये इन् एक इति इति कारणात् तस्य लोपः भवति, सा एव अवशिष्टः भवति, पट् प्लस् सा। अस्तु, इदानीम् एक नूतन धातुः मिलति, तत्र प्रक्रिया भवति, तन्निमित्तं सूत्राणि सन्ति। एक प्रक्रियाम् अपि प्रक्रियाविषये वयं दृष्टवन्तः। पट् धातोः बहु सूत्राणाम् अत्र प्रयोगः भवति। अनन्तरं सः यदा यदा धातुः मिलति, पुनः सः धातुः परस्मैपदी वा आत्मनेपदी वा उभयपदी वा इति वयं कथं ज्ञातुं शक्नुमः? प्रश्नः जायते। तदा पाणिनिः सूत्रद्वारा उक्तवान्, सन् प्रत्यययोजनात् पूर्वं धातुः अर्थात् औपदेशिकधातुः। पाणिनिः अत्र धातुपाठे यथा उक्तमस्ति धातुः विषये तदेव अनुवर्तते। पूर्वं परस्मैपदी धातुः वा? सन् योजनात् परम् अपि परस्मैपदी भवति। पूर्वम् आत्मनेपदी वा? सन् योजनात् परम् आत्मनेपदी भवति। पूर्वम् उभयपदी वा? सन् योजयति चेत् पुनः यः धातुः मिलति सः उभयपदी भवति। परस्मैपदी चेत् परस्मैपदी, आत्मनेपदी चेत् आत्मनेपदी, उभयपदी चेत् उभयपदी। प्रायः अत्र अपवादाः भवन्ति एव। अपवादः भवति, पुनः अपवादस्य अपवादः भवति। तत्सर्वम् अत्यन्त विरलः एव। अहम् अद्य अथवा ह्यः रात्रौ प्रेषितवान्। तत्र सूत्राणि अपि सन्ति। समयः अस्ति चेत् एकवारं पश्यामः। किन्तु सामान्यतया
अनुवर्तते पूर्ववत् भवति सूत्रमपि अस्ति पूर्ववत् इति एकं सूत्रम् अस्ति किन्तु भाषा इत्युक्ते अपवादाः भवन्ति एव पुनः अपवादस्य अपवादः अपि अत्र अस्ति यावत् किमपि सन्देहः अस्ति वा वयम् अग्रे गच्छामः वा वयं परस्मैपदी धातु पट् वयं स्वीकृत्य पट् विषये किञ्चित् तिङन्तरूपाणि लट् लकारे वयं दृष्टवन्तः अनन्तरम् अत्र उदाहरणवाक्यानि अपि कृदन्तम् उपयुज्य वयं दृष्टवन्तः इदानीं शीङ् धातु स्वप्ने शीङ् शिशुः शेते शीङ् धातु तस्य सन्नन्तरूपाणि अनन्तरं तस्य लट् लकार रूपाणि अनन्तरं नुल् तृच् योजयित्वा कीदृशरूपं मिलति वाक्ये कथं तस्य प्रयोगः एतत् सर्वम् अत्र अस्मिन् लेखे अस्ति वयम् एकवारं शीघ्रं दृष्ट्वा अग्रे गच्छामः अत्र लट् शीङ् शेते भवति सामान्य लट् किन्तु अत्र शीङ् प्लस् सन् योजयामः चेत् शिशैषते शिशैषेते शिशैषन्ते शिशैषसे शिशैषेथे शिशैषद्वे शिशैषे शिशैषावहे शिशैषामहे एतत् रूपं दृष्ट्वा एव वयं वक्तुं शक्नुमः किञ्चित् काठिन्यम् अस्ति इति शेते कुत्र शिशैषते कुत्र कारणम् अत्र अभ्यासः इति एकः विषयः भवति द्वित्वं भवति पुनः अभ्यासस्य अङ्गस्य परिष्कारः भवति एतत् सर्वं भवति इति कारणात् ईदृशरूपं मिलति किन्तु शिशैष वयं जानीमः चेत् तदनन्तरं वत्सुलभं भवति शिशैष सन्नन्त धातु यदा शीङ् शीङ् इति किमर्थं सामान्यतया वदामः इत्युक्ते शी इत्युक्ते कदाचित् छात्राणाम् अवगमनं भवति न भवति इति कारणात् अनुबन्धसहितं वयं वदामः तावदेव किन्तु इङ् एकः अनुबन्धः इति कारणात् तस्य लोपः भवति शी एव अवशिष्टः उदाहरणार्थम् अत्र कृ धातु डुक् क्रिञ्ज् इति एव धातुपाठे अस्ति पाणिनि धातुपाठे डुक् क्रिञ्ज् इति अस्ति डुक् क्रिञ्ज् करणे अत्र कृ एव अवशिष्टः अन्य सर्वं डु निञ्ज् सर्वं इत् अनुबन्धः लोपः भवति तादृशमेव धातुपाठे पठ इति अस्ति तद् अकारः अन्ते विद्यमान अकारः एकः अनुबन्धः तस्य लोपः भवति इति कारणात् अवशिष्टः पट् अनन्तरं पट् प्लस् ति यदा वयं योजयामः मध्ये एकः शप् भवति इति कारणात् पठति इति रूपं मिलति किमर्थं पाणिनि अनुबन्धसहितम् उक्तवान् धातूनां विषये इत्युक्ते वयं कथं ज्ञातुं शक्नुमः एषः धातुः सेट् वा अनिट् वा वेट् वा अथवा एषः धातुः आत्मनेपदी वा परस्मैपदी वा उभयपदी वा अतः धातुः अन्य व्याकरणरीत्या तस्य कार्यं कीदृशं भवति एतत् सर्वं वयं कथं ज्ञातुं शक्नुमः तन्निमित्तम् अनुबन्धः अस्तु इदानीं वयम् अग्रे गच्छामः इदानीं शिशैष धातु पट् धातु अनन्तरं त्वा इति कृत् प्रत्ययं योजयित्वा पठित्वा इति रूपं मिलति तादृशमेव अत्र शिशैष धातु सन्नन्त धातु तत्र एक धातु इति कारणात् कृत् प्रत्ययं योजयितुं शक्नुमः यदा कृत् प्रत्ययं योजयामः किं मिलति इत्युक्ते एक प्रातिपदिकं मिलति अतः शिशयिषित्वा त्वा एक आर्धधातुकप्रत्ययः फलादि इति कारणात् इडागमः भवति अतः अत्र शाशी भवति
अतः इदानीं शित्वा इति श्रूयते अन्ते शिशयिषित्वा तुमुन् तुमुनपि बलादि अनन्तरम् एतद् आर्धोत्कप्रत्ययः अतः इडागमः भवति अतः धातु तो शिशयिष अनन्तरं तुमुन् तुम् एव अवशिष्टः उ इत् लोपः इन् लोपः तुम् अवशिष्टः इडागमः भवति पूर्वम् इ भवति अतः शिशयिषितुम् इति रूपं मिलति शिशयिष इक्तवतु शिशयिषितवान् स्त्रीलिङ्गे शिशयिषितवती नपुंसकलिङ्गे शिशयिषितवत् सर्वं टङ्ग् ट्विस्टर् अनन्तरम् इक्त शिशयिषितः स्त्रीलिङ्गे शिशयिषिता शिशयिषितं नपुंसकलिङ्गे अनन्तरं शानच् शानच् एक सार्वधातुकप्रत्ययः अतः इडागमः न भवति अतः ईश अत्र षकारात् पूर्वं अथवा परे इकारः न भवति पश्यतु शानच् केन कारणेन शानच् पूर्वं पिपटिष तत्र वयं शत्रु योजितवन्तः कारणं परस्मैपदी इति कारणात् अत्र शिशयिष धातु आत्मनेपदी रूपं स्वीकरोति कारणं शीङ् आत्मनेपदम् अतः पाणिनिना उक्तवान् यत् धातुपाठे आत्मनेपदी चेत् पुनः एषः धातुः अपि आत्मनेपदी इति आत्मनेपदी भवति चेत् शानच् एव अतः अत्र शानच् शानच् अपि एक शित् शित् इति कारणात् सार्वधातुकप्रत्ययः सार्वधातुकप्रत्ययः इति कारणात् अत्र इडागमः नास्ति अतः शिशयिषा शिशयिषमानः पुनः आन एव अवशिष्ट इष् गच्छति इच् गच्छति अनन्तरम् आन एक मुखागमः भवति पूर्वम् अकारः अस्ति चेत् एतत् सर्वं वयं पूर्वं दृष्टवन्तः शिशयिषमानः एषः तु किं भवति अत्र पुल्लिङ्गरूपं भवति स्त्रीलिङ्गरूपं विशेषं भवति इति कारणात् विशेषणं भवति इति कारणात् विशेष्य पुल्लिङ्गे भवति चेत् एतदपि पुल्लिङ्गरूपं स्वीकरोति अनन्तरं विशेष्यं स्त्रीलिङ्गं स्वीकरोति चेत् एतद् विशेषणं स्त्रीलिङ्गं स्वीकरोति अतः अत्र रूपत्रयं मिलति एव शिशयिषमाण एक प्रातिपदिकम् अनन्तरम् अत्र सुप् योजयित्वा शिशयिषमाणः शिशयिषमाणा टाप् योजयित्वा शिशयिषमाणा स्त्रीलिङ्गे अनन्तरं शिशयिषमाणं नपुंसकलिङ्गे भवति अनन्तरं तद्यत् अत्र तद्यत् एक सार्वधातुकप्रत्ययः अनन्तरं वल्लादि अतः इडागमः भवति अतः अत्र पश्यतु शिशयिषितव्यम् अनन्तरम् अनीयर् अनीयर् मध्ये इडागमः न भवति अतः शिशयिषनीयम् अनन्तरं शिशयिष उ शिशयिषुः अत्र पश्यतु धातुः शिशयिष अत्र एक अकारः अस्ति परे एक उकारः एक स्वराक्षरम् अस्ति एतद् कस्मिन् स्तरे अस्ति इत्युक्ते एतद् प्रातिपदिकस्तरे अस्ति इदानीं पदसंज्ञां न प्राप्तम् अतः अथवा अकारस्य लोपः भवति एकसूत्रं तदपि अहं प्रेषितवान् पुनः अनन्तरं पश्यामः अत्र अकारस्य लोपः भवति अतः अत्र शिशयिष् उ शिशयिषु अनन्तरं सुप् योजयित्वा शिशयिषुः इति भवति कारणं किं किमर्थं पाणिनि अत्र अकारस्य लोपं कृतवान् तद् कुत्र कुत्र इत्युक्ते अपदान्तस्तरे पदान्त भवति चेत् उ अनन्तरम् अत्र एक गुणसन्धि भवति अत्र गुणसन्धिं निवारयितुं सः इष्टवान् अतः अकारस्य लोपं कृतवान् एकसूत्रद्वारा अकारलोपः भवति अतः सन्धिकार्यं न भवति शिशयिषु अनन्तरं सुप् योजयित्वा शिशयिषुः अनन्तरं शिशयिषा स्त्रीलिङ्गे अतः यदा स्त्रीलिङ्गम् आवश्यकं चेत् उ अपि एक कृत् प्रत्ययः उ योजयति चेत् अत्र स्त्रीलिङ्गप्राप्तिः न मिलति इति कारणात् आ प्रत्ययं योजयतु अनन्तरं टाप् योजयतु अतः शिशयिष अनन्तरम् अत्र शिशयिष
पुनः अत्र सवर्णदीर्घसन्धिः न भवति, कारणं पदान्ते नास्ति। अनन्तरम् अत्र अन्य एकं सूत्रमस्ति। अकार परे एक अकारः अस्ति चेत् द्वयमपि गुण अक्षरम् इति कारणात्, ह्रस्व अकारात् परे अकारः एक गुण अक्षरम् इति कारणात् एक पररूपगुण एव एकादेशः भवति इति एकं सूत्रम्। अतः अत्र आ प्लस् आ एव भवति, आ न भवति। अतः शिशैष पुनः अनन्तरं टाप् योजयित्वा शिशैष। शिशैष प्लस् नुल्, शिशैषकः, नुल् अक। अत्र अक इति यद्यपि नुल् एक आर्धधातुकप्रत्ययः, ऊ स्थाने अक आदेशः एक सूत्रमस्ति। ऊ स्थाने अक आदेशः, यू स्थाने अन आदेशः इति। अतः अक एक वल् मध्ये नास्ति, वल् प्रत्याहारे नास्ति इति कारणात् अत्र इडागमः नास्ति। अतः शिशैषकः। स्त्रीलिङ्गे अक स्थाने तस्य इ आदेशः अस्ति, अतः इक भवति। अनन्तरं टाप् योजयतु, शिशैषिका। अतः अत्र इकारः श्रूयते, किन्तु पुल्लिङ्गे इकारः न श्रूयते। एतत् सर्वं किञ्चित् ज्ञानं नास्ति चेत् किं भवति? भ्रमणं भवति केन कारणेन, अथवा कण्ठस्थीयं करणीयम् इति भवति। किञ्चित् व्याकरण पृष्ठभागे किञ्चित्, पूर्णतया अहमपि न जानामि, व्याकरणम् अहमपि न जानामि, किञ्चित् एव स्पर्शनं कृतवान्। किञ्चित् स्पर्शनं किमर्थम् इत्युक्ते अस्माकं किञ्चित् किं वदामः, कष्टनिवारणं भवति अथवा सन्देहनिवारणं भवति, तन्निमित्तम्। अनन्तरं शिशैष प्लस् त्रिच्, त्रिच् अत्र वलादि इति कारणात् अत्र इडागमः अस्ति। अतः शिशैषिता। शिशैषितृ प्रातिपदिकं, पितृ पिता भवति, तादृशम् अत्र नेतृ नेता भवति। अतः शिशैषितृ, शिशैष, शिशैषितृ इडागमः भवति, तदेव शिशैषिता भवति। सर्वं टङ्ग् ट्विस्टर्। इदानीम् उदाहरणानि वयं पश्यामः। यूयं कुत्र शिशैषद्वे, यूयम् अस्ति इति कारणात् तत्र लट्, शिशैषद्वे। त्वं कियदपि बहिः शिशैषस्व, अहं त्वां बहिः न शाययिष्यामि। अत्र निच्, शाययिष्यामि, कः अर्थः? एकः युवकः बहिः एव अहं शयनं कर्तुम् इच्छामि इति वदति। तदा तस्य पिता अथवा कोऽपि तं वदति, न, भवान् किमपि वदतु, बहिः भवान् शयनं कर्तुम् अनुमतिं न ददामि इति वदति। अत्र अलङ्काररीत्या कथं सुन्दरमस्ति वाक्यं भवतु एकवाक्यं। त्वं कियदपि बहिः शिशैषस्व, अहं त्वां बहिः न शाययिष्यामि। एक निच्। अत्र निच् मध्ये इदानीं शाययिष्यामि अत्र परस्मैपदिरूपं स्वीकरोति। कारणम् अत्र एषः नियमः नास्ति। कारणं निच्, निच् विषये भिन्नं, किन्तु सन् विषये भिन्नम्। इदानीं सन्नतः पुनः वयं निच् आनीतवन्तः इति कारणात् निच् मध्ये यत् अस्ति तद् निच् मध्ये तु रूपद्वयं मिलति एव। अतः शाययिष्यामि इति लट् रूपं स्वीकृतम्। एते यस्मिन् प्रकोष्ठे अशिशैषन्थ, तत्र एतत् लङ्, एते यस्मिन् प्रकोष्ठे शिशैषन्त, तत्रैव सर्पः निरगच्छत्। यत्र ये शयनं कर्तुम् इष्टवन्तः, शयितवन्तः, तस्मिन् प्रकोष्ठे एकः सर्पः अपि आसीत्। सः रात्रौ सर्पः बहिः गतवान्, निरगच्छत्। ब्रह्मचारिणा दिवा न शिशैषितव्यम्, शिशैषितव्यम्। दिवा इत्युक्ते पूर्वाह्ने अथवा पराह्ने, रात्रिसमये नास्ति चेत् दिवा। दिवा, ब्रह्मचारी दिवा काले शयनं न करणीयम् इति वदति, शिशैषितव्यम्।
तदेव इदानीम् अन्यर् योजयामः चेत् ब्रह्मचारिणा दिवा न शिशईषनीयम् अत्र षकारः एव अस्ति अत्र शिकार इति तव्यत् सर्वं वयं दृष्टवन्तः सः उषःकाले कदापि शिशईषितवान् इदानीम् उक्तवतु तवत् पुल्लिङ्गे सा उषःकाले कदापि शिशईषितवती अहं शिशईषित्वा अत्र आगतवान् त्वान्तम् एषः रोगी शिशईषितुं प्रयतते रोगी अस्ति किल तस्य न भवति शयनं न भवति एतान् शिशईषून् वृद्धान् यज्ञशालायां शायय केचन वृद्धाः सन्ति ते शयनं कर्तुम् इच्छन्ति स्वपितुम् इच्छन्ति अतः तत्र एक अधिकारी वदति एतान् शिशईषून् वृद्धान् एतान् अत्र नुल् एतान् शिशैषकान् वृद्धान् यज्ञशालायां शायय अत्र नुल् अतः पूर्वं तु उ अनन्तरम् एताः शिशैषिकाः वृद्धाः यज्ञशालायां शायय नुल् स्त्रीलिङ्गे एतानि शिशैषितॄन् वृद्धान् यज्ञशालायां शायय अत्र त्रिच् पुल्लिङ्गरूपम् अनन्तरं तत्र बहुवचने अस्ति द्वितीयाविभक्ति अस्तु अहम् अधुना न पठामि शिशईषा मां बाधते अत्र शिशईषा एक वेदना अतः पुनः पुनः निद्रा भवति अतः अहम् अधुना न पठामि अत्र मम बहु इदानीं किं भवति निद्रा भवति अतः बाधते शिशईषा यदा बुभुक्षा पिपासा बुभुक्षा मां बाधते पिपासा मां बाधते शिशईषा मां बाधते अत्र किमपि सन्देहः अस्ति वा पुनः पुनः पठनीयं लघु लघु वाक्यानि लिखन्तु किमर्थम् एतत् सर्वम् अत्र दर्शितम् इत्युक्ते सन् अत्र कृदन्तरूपे अपि वाक्यप्रयोगे कथं भवति इति दर्शनार्थं किन्तु अस्माकं परीक्षा मध्ये ईदृशं न पृच्छन्ति यत् अस्माकं पुस्तके अस्ति तद् पर्याप्तमेव किमपि सन्देहः नास्ति चेत् वयम् अग्रे गच्छामः महोदय दिवा इत्युक्ते किं वदति पहल् दिवा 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 इत्युक्ते पहल् पहल् सूर्योदयात् सूर्य अस्तमनपर्यन्तं दिवा धन्यवादः महोदय अन्य किमपि सन्देहः अस्ति वा अस्तु इदानीं वयं किं कुर्मः पुस्तकपठनात् पूर्वं किञ्चित् अभ्यासं कृत्वा एतदपि पश्यामः इदानीं केवलं वयम् एकरूपमेव दृष्टवन्तः पिपठिष्यति इति इदानीम् अत्र अन्यरूपाणि अपि पिपठिष्यति पिपठिष्यतः पिपठिष्यन्ति पिपठिष्यसि पिपठिष्यथः पिपठिष्यथ पिपठिष्यामि पिपठिष्यावः पिपठिष्यामः अत्र लट् लकारे अत्र लट् लोट् लङ् लृट् विधिलिङ् एतेषां विषये अस्माकं परिचयः अस्ति अस्माकं सम्भाषणे वा अथवा पठने वा एतेषामेव वयं प्रयोगं कर्तुं समर्थाः यद्यपि 10 लकाराः सन्ति 10 लकारेषु अस्माकं सामर्थ्यं नास्ति किन्तु लट् एक वर्तमानकाले लट् भूतकाले लङ् भविष्यत्काले लृट् आज्ञा लोट् अनन्तरं मिदिलिङ् तावदेव अतः तेषां रूपाणि अत्र लिखितानि सन्ति सर्वं मया पठनीयमिति न भवन्तः पठन्तु अत्र लोट् मध्ये पिपठिष्यतु पिपठिष्यथां पिपठिष्यन्तु तादृशं भवति अनन्तरं लृट् मध्ये पिपठिष्यति
पिपठिष्यति पिपठिष्यतः पिपठिष्यन्ति अत्र इषि योजनीयः लट् रूपात् अनन्तरं लङ् लङ् मध्ये आरम्भे अकारः भवति अपिपठिषत् पिपठिषत्तां पिपठिषन् लट् रूपम् अनन्तरं विधिलिङ्गे पिपठिषेत् पिपठिषेथां पिपठिषेयुः सर्वम् अत्र परस्मैपदिरूपाणि आत्मनेपदी अत् पुनः अत्र वर्तमानकाले शीङ् धातु शिशैषते शिशैषेते शिशैषन्ते वन्दते वन्देते वन्दन्ते तादृशमेव रूपाणि भवन्ति अनन्तरम् अत्र लोट् शिशैषतां वन्दतां वन्देतां वन्दन्तां तादृशरूपं भवति अनन्तरं लिट् शिशैष्यते शिशैष्यते अत्र पुनः एष् योजयतु शिशैष्यते शिशैष्येते शिशैष्यन्ते एतानि रूपाणि भवन्ति लिट् मध्ये अनन्तरं लङ् आरम्भे अकारः भवति अशैषथ कारणम् अत्र आत्मनेपदी इति कारणात् अन्ते इत् न भवति तकारः भवति अनन्तरं विधिलिङ् शिशैषेथ शिशैषेथ यातां आत्मनेपदी इति कारणात् शिशैषेयातां शिशैषेरन् एतत् सर्वं रूपाणि सर्वं वयं कथम् एतेषाम् उपयोगं कर्तुं कियत् कालः आवश्यकः अस्माकम् इच्छानुसारम् अथवा सामर्थ्यवर्धनानुसारं भवति नो चेत् ईदृशरूपाणि भवन्ति इति वयं जानीमः तावदेव एतेषां प्रयोगं कर्तुं किञ्चित् कष्टं निश्चयेन भवति एव अस्माकं स्तरः आरम्भस्तरे अस्ति इति कारणात् अस्तु इदानीम् अन्य एकं पश्यामः वा अत्र बहूनाम् इत्युक्ते यत् आवश्यकम् इति चिन्तितं इतोपि अधिकं करणीयं चेत् कुर्मः किन्तु तस्य प्रयोगः न अधिकं न भवति इति कारणात् केचन अहं तिङ् मात्रेण अत्र उट्टङ्कनं कृतवान् अत्र पश्यतु धातु अस्ति आप् व्याप्तौ आप्नोति तद् परस्मैपदम् अनन्तरम् इदानीम् आप् प्लस् सन् ईप्स इति धातु मिलति अनन्तरं सुलभं भवति कारणं परस्मैपदी इति कारणात् ति ईप्सति अनन्तरम् इच्छा टाप् योजयतु ईप्स प्लस् टाप् ईप्सा ईप्स जानाति चेत् ईप्सति ईप्सा ईप्सुः अत्र सकारः अस्ति अत्र उ योजयतु ईप्स अकार निष्कास्य ईप्सु उ ईप्सुः उ एक कृत् प्रत्ययः तद् तत्शील अर्थे उ तस्य प्रयोगः भवति अथवा अत्र इच्छुः अर्थे इति पाणिनिः किम् उक्तवान् तत्शीलार्थे उ प्रत्ययः एकैकार्थे एक प्रत्ययः भवति तत्शील इति उ प्रत्ययः अनन्तरं तादृशमेव कृ धातु करोति अतः यत् नीलवर्णे दर्शितं धातु मध्ये तत्सर्वं पाणिनिना एक धातु वदति चेत् आप् तस्य अर्थः कः इति सप्तमी एकवचने वदति तस्य शैली अतः व्याप्तौ कृकरणे खादि भक्षणे गम् गतौ अनन्तरम् अन्त गम् पार्श्वे गच्छ इति लिखितमस्ति तद् गच्छ गम् धातोः आदेशः गच्छ कुत्र सार्वधातुकलकारेषु एव गच्छ इति आदेशः सार्वधातुकलकाराः चत्वारः लट् लोट् लङ् विधिलिङ् तत्र एव गच्छ गच्छेत् गच्छामि गच्छतु अगच्छत् इति गच्छ रूपं भवति किन्तु इदानीं लिट् मध्ये गच्छ रूपं मिलति वा न गमिष्यति इत्येव भवति कारणं लिट् सार्वधातुकलकारः न
अतः लकार मध्ये अपि सार्वधातुक आर्धधातुक सर्वं भवति। अतः यत्र ब्राकेट् मध्ये आदेश गम् स्थाने गच्छ आदेश सार्वधातुक लकारेषु इति अर्थ अवगमनं वयं कुर्मः चेत् पर्याप्तं। पुनः सार्वधातुक लकाराः चत्वारः लट् लोट् लङ् विधिलिङ् तदपि अहं दर्शितवान्। अनन्तरं गम् धातु इदानीं जिगमिष भवति सन् परे योजयामः चेत् इदानीं जिगमिष अकारान्त धातु किन्तु पट् हलन्त धातु गम् हलन्त धातु किन्तु अत्र सन् सर्वं किमपि हलन्त धातु नास्ति अजन्त धातु एव अच् अच् धातु अच् अन्त अथवा अकारान्त इति वदामः पश्यतु। अनन्तरं तद् सुलभं भवति चिकीर्ष जानीमः चेत् अनन्तरं ति योजयतु कारणं कृ कृ उभयपति अहम् एकमेव दर्शितवान् चिकीर्षति इति किन्तु चिकीर्षते अपि शुद्धं कारणम् उभयपति इति कारणात् ते अन्त अपि भवितुमर्हति। चिकीर्षा चिकीर्षुः यदा बुभुक्षा पिपासा सर्वं स्त्रीलिङ्गरूपमेव जिगीषा जेतुमिषा सर्वं भवन्तः एकवारं पश्यन्तु दृश्य सर्वं पठामः चेत् समयः वृथा गच्छति। भवन्तः सुखेन गृहे उपविश्य पठन्तु। अस्तु इदानीं वयम् अग्रे गच्छामः। अन्यत्र किमपि अस्ति वा? प्रक्रिया अनन्तरं पश्यामः। प्रत्ययानां विषये वयं दृष्टवन्तः लकाररूपाणि। अस्तु इदानीं वयं पुस्तकं स्वीकुर्मः। कृपया सर्वे पुस्तकम् उद्घाटयन्तु। किमपि सन्देहः अस्ति चेत् कृपया पृच्छतु। सन्देहः अस्ति वा? बहवः सन्ति किम् इति पृच्छामि इति स्थितिः वा? एकः भवति चेत् अहं प्रष्टुं शक्नोमि। सर्वं सन्देहमयमस्ति तादृशस्थितिः वा? तावदेव तदेव वा? आम् चिन्ता मास्तु। पुनः पुनः पठामः चेत् किञ्चित् ज्ञानं भवति। तथापि पाणिनि अपि ज्ञातवान् किञ्चित् सामान्यजनानां कष्टं भवति इति। अतः यदा सन् इण्ट्रोड्यूस् कृतवान् सः तत्र सूत्रे वा इति लिखितवान्। वा इत्युक्ते अत्र विकल्पेन सन् प्रत्यय योजनेन विना अपि योजनं विना अपि अत्र वाक्यं शुद्धम् इति एव उक्तवान्। अस्तु इदानीं पुटसङ्ख्या 162 षष्टि उत्तर 100 सन्नन्तः ज्ञानं विज्ञानसहितं शीर्षकम्। अत्र आरम्भे भगवद्गीता श्लोकाः सन्ति अथवा उद्धृत पङ्क्तयः सन्ति। अत्र स्थूल अक्षरैः मुद्रितानि पदानि सन्नन्तपदानि। युत्सवः युत्सुं चिकीर्षुः आरुरुक्षोः जिज्ञासुः एतानि पदानि सन्नन्तपदानि। एतेषां विग्रहवाक्यम् इदं भवति। युत्सवः योद्धुम् इच्छवः। अतः गुरु शब्दवत् गुरुः गुरु गुरवः। युत्सुः युत्सु युत्सवः। अनन्तरं तुमुन् युत्सुं योद्धुम् इच्छुः तम् अनन्तरं कमा कृत्वा विभक्ति द्वितीया विभक्ति मध्ये अस्ति चेत् तत्र एकवचने अस्ति चेत् तम् इति सूचयामः कमा कृत्वा। अनन्तरं षष्ठी भवति चेत् तस्य सर्वम् आरुरुक्षोः आरोढुम् इच्छुः तस्य जिज्ञासुः ज्ञातुम् इच्छुः
एतत् सम्भाषणम् उच्चैः पठत। गुरो, अहं विज्ञानं पिपठिष्यामि, कृपया मां बोधयतु। वत्स, किमर्थं भवान् शास्त्रं विहाय आधुनिकविषयं पिपठिष्यति? गुरो, यद्यपि विज्ञानम् आधुनिकविषयः इति प्रसिद्धः, तथापि अस्माकं ऋषयः अपि वैज्ञानिकाः एव आसन् खलु, अतः जिज्ञासे। यदि भवान् शुश्रूषते तर्हि अहं तुभ्यं प्राचीनानां ऋषीणां योगदानं किमिति विवदिष्यामि वक्तुम् इच्छामि। गुरुवर्य, कृपया विवृणोतु। विज्ञानं नाम यत्किञ्चित् वस्तूनि सूक्ष्मं ज्ञानं बुद्धिशक्तेः विवेकस्य सदसदोः गुणदोषाणां च निर्धारणे सामर्थ्यं विज्ञानम् इति वक्तुं शक्यते। बहवः ऋषयः वैज्ञानिकाः एव आसन्। ते के? छात्रः पृच्छति। आर्यभट्टः, भास्करः, गौतमः, कणादः, भारद्वाजः, चरकः, सुश्रुतः इत्यादयः सर्वे वैज्ञानिकाः। पुरवः किन्तु वैज्ञानिकाः अपि। एतैः खगोल गणित आयुर्वेद शिल्पशास्त्रादिषु ग्रन्थाः रचिताः। आर्यभट्टस्य विषयं मां किञ्चित् विवृणोति किम्? कुतो न? आं निश्चयेन वदिष्यामि अथवा वदामि। आर्यभट्टः खगोलशास्त्रज्ञः। तदीये आर्यभट्टीये ग्रन्थे वृत्तगणनं, त्रिकोणमितिः, ट्रिग्नोमेट्री, गृहसञ्चारः, परिधिः, क्षेत्रव्यवहारः, कालस्य विविधघट्टा, भूमण्डलस्य स्वरूपम् इत्यादयः बहवो विषयाः समुपवर्णिताः सन्ति। वैद्यकीये अपि बहवः परिश्रमम् अकुर्वन् इति श्रूयते। किं तत् सत्यम्? आम्, सत्यम्। चरक सुश्रुतादयः तत्काले एव शस्त्रचिकित्सा विधानं प्रतिपादितवन्तः। सर्जरी सुश्रुतसंहितायां छेद्यः, भेद्यः, लेख्यः, वेद्यः, एष्यः, आहार्यः, विस्राव्यः, सीव्यः च इति अष्टविधाः चिकित्साक्रमाः निरूपिताः वर्तन्ते। सुश्रुतः सुनम्य चिकित्सा, प्लास्टिक् सर्जरी लिखितमस्ति, कर्मणि निपुणः आसीत्। वेदपुराणेषु अपि वैद्यकीय, आयुर्वेद, प्राणिविज्ञान, मनोविज्ञानादय विषयाः वर्तन्ते। सैकालजि अपि। आचार्य, विज्ञानं पिपठिषुः जिज्ञासुश्च अस्मि, कृपया मां बोधयतु। ज्ञानविज्ञानयोः अध्ययनं सर्वेणामपि अवश्यं कर्तव्यमेव। यदि भवान् इच्छति तर्हि उपदिदिक्षामि, त्यजतु चिन्ताम्। एतस्मिन् सम्भाषणे स्थूलाक्षरैः मुद्रितानां पदानां विग्रहवाक्यम् अधः लिखितमस्ति। पुरतः स्थिते रिक्तस्थाने तानि पदानि यथोदाहरणं लिखत। अत्र लेखमध्ये किं विवरणं, कस्य विवरणम् अथवा किम् उक्तम् इति अवगमनं भवति वा न वा? अत्र पदानि सन्नन्तपदानि, किन्तु सन्नन्तपदानि स्थाने सामान्य एक क्रियापदं योजयामः चेदपि अर्थः अवगमनं भवति। अत्र इच्छति इच्छति अर्थे उक्तवान्, तावदेव। अत्र किमपि सन्देहः अस्ति वा? महोदय, आधुनिक इति पदम् अधुना इति पदस्य तद्धितं वा महोदय? आधुनिक। अस्तु अस्तु, धन्यवादः।
अग्रे गच्छामः वा? अस्तु, अत्र इच्छति इच्छार्थे एव सन् इत्युक्ते इच्छार्थे एकसूत्रम् अस्ति, अतः इच्छार्थे सन्। बट् पिपठिष्यामि अत्र उत्तमपुरुष एकवचने अस्ति, अतः पिपठिष्यति प्रथमपुरुष एकवचने अस्ति। ज्ञातुम् इच्छामि कोऽपि वदति वा? एतत् कष्टम्, अतः अहमेव वदामि। जिज्ञासते जिज्ञासते जिज्ञासामि सामि जिज्ञासे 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 आम् जिज्ञासे ज्ञातुम् इच्छामि अस्ति किल, अतः वन्दे एकवचनम् आवश्यकम्। प्रथम एकवचनम् आत्मनेपदी उत्तम एकवचनम् उत्तमपुरुष एकवचनं। महोदय जिज्ञासते आत्मनेपदी इति कारणात् जिज्ञासे अहं वन्दे तादृशं जिज्ञासे वा? आम् आम् श्रोतुमिच्छति शुश्रूषते शुश्रूषते वदितुम् इच्छामि, अत्र वक्तुम् इच्छामि वदितुम् इच्छामि। वदितुम् इत्युक्ते वद् धातु, वक्तुम् इच्छामि इत्युक्ते वच् धातु, धातुद्वयम् अस्ति, अर्थः समानः एव, अत्र वद् धातु स्वीकृतम्। विवदिष्यामि विवदिष्यामि विवदिष्यामि। पठितुम् इच्छुः पिपठिष्युः पिपठिष्युः। ज्ञातुम् इच्छुः जिज्ञासुः जिज्ञासुः उपदेष्टुम् इच्छामि। उपदिष्यामि कष्टम्, उपदिष्यामि। अस्तु, अत्र यत् सर्वं लेखतः स्वीकृतमस्ति। इदानीम् अत्र उपदिदिक्षामि तस्य अर्थं वयं न जानीमः चेत् इदानीं वयं ज्ञातुं शक्नुमः। अत्र उपदेष्टुम् इच्छामि एव उपदिदिक्षामि इति भवति। अस्तु, एतस्मिन् सम्भाषणे पूर्वतनेषु गीतावाक्येषु च स्थूलाक्षरैः मुद्रितानि सन् प्रत्ययान्तानि पदानि सन्ति। अधुना वयं सन्नन्तानां ज्ञानं प्राप्नवाम। धातोः इच्छार्थे सन् प्रत्ययः भवति। यथा पट् सन्, ततः पट् इत्यस्य द्वित्वं भवति, अभ्यासः द्वित्वं भवति, पूर्वम् अभ्यासः सर्वम् अस्ति। पट् पट् सन् कारणम् एक सन् प्रत्ययस्य लक्षणं। सन् प्रत्यय परे भवति चेत् अङ्गकार्यं कीदृशं भवति इति पाणिनिना उक्तमस्ति सूत्रेषु, अतः एव सर्वं भवति। पट् परे निच् भवति चेत् कीदृश अङ्गकार्यं भवति इति पाणिनि सूत्रेषु वयं द्रष्टुं शक्नुमः। अतः सर्वं सूत्रम् आधारीकृत्य अत्र भवति। अत्र द्वित्वं भवति, पट् पट् सन्, ततः एकं प्रेषितवान् अपि पूर्णतया। ततः शिष्टायां प्रक्रियायां कृतायाम् अन्य सूत्राणि सन्ति, तत्सर्वं कृत्वा अनन्तरं पिपठिष्यति इति रूपं सिद्ध्यति। एकम् अहं प्रेषितवान् अपि। अन्य रूपाणि अपि भवन्तः इच्छन्ति चेत् अत्र नेट् मध्ये मिलति, अष्टाध्यायी इति एक सैट्, तत्र गच्छतु। तत्र किमपि अहं प्रेषितवान् किल सूत्राणि, तानि अत्र पश्यतु, तत्र अधिकविवरणं भवति। अत्र पुनः सर्वं मिलति। अन्यधातूनामपि रूपाणि कथं मिलन्ति इति अत्र भवन्तः द्रष्टुं शक्नुवन्ति। अनन्तरं पट् धातोः सन् प्रत्यये लट् लकारे इमानि रूपाणि भवन्ति, तत्सर्वं वयं दृष्टवन्तः। पठितुम् इच्छा इत्यर्थे पिपठिषा स्त्रीलिङ्गं, पठितुम् इच्छुः इत्यर्थे पिपठिषुः इति च रूपद्वयं रूपं मिलति। अस्तु, अनन्तरम् इच्छति इच्छा इच्छुः पठितुं कर्तुं ये सर्वम् अहं टेबल् प्रेषितवान्, भवन्तः पठितवन्तः एव। अतः पुनः अत्र न आवश्यकं। ये सर्वं यदपि अत्र उट्टङ्कितं
अन्ये केचन धातूनां विषये अपि अहम् उट्टङ्कितवान्। ततोपि अधिकम् उट्टङ्कितुं शक्नोमि, कारणं सर्वं नेट् मध्ये मिलति एव, किन्तु प्रयोजनं नास्ति। वयं तेषाम् उपयोगं कदा कुर्मः इति अहं न जाने, अतः पर्याप्तम् इति त्यक्तवान्। विशेषः जिज्ञासते, शुश्रूषते, दिदृक्षते, विवन्दिषते, विवर्धिषते इत्येषां तु आत्मनेपदान्तानाम् इमानि रूपाणि भवन्ति। अत्र एकः विषयः अस्ति। अत्र पश्यतु, जिज्ञासते धातुज्ञा जानाति परस्मैपदी, किन्तु अत्र सन् योजयित्वा जिज्ञासते आत्मनेपदी। कारणं ये सर्वम् अपवादः मुक्तवान् किल, अपवादः सूत्रमस्ति, अतः अत्र आत्मनेपदी रूपं। शृणोति, श्रु एव किल, शुश्रूषते, तत्रापि सूत्रकारणात् शृणोति परस्मैपदी, किन्तु अत्र आत्मनेपदी रूपं, ये सर्वम् अपवादमध्ये गच्छति। अनन्तरं दिदृक्षते, दृश्य पश्यति परस्मैपदी, किन्तु अत्र सन् आत्मनेपदी, पुनः अपवादः, तेन कारणेन सर्वम् अत्र लिखितवन्तः। विबन्धिषते, वन्द् वन्दते, अत्र किमपि नास्ति। वर्ध वर्धते, विवर्धिषते। अतः अस्माकम् उदाहरणे आत्मनेपदी यदा प्रदर्शयति तदा यत् पूर्वम् आत्मनेपदी आसीत् तदपि अत्र द्वयं, वन्द् वर्ध। अन्य जिज्ञासते, शुश्रूषते, दिदृक्षते, तत्र पूर्वं तद् सन् पूर्वं परस्मैपदी, सन् परे, योजनात् परे इदानीम् आत्मनेपदी। अस्तु, जिज्ञासते, जिज्ञासेते, जिज्ञासन्ते, जिज्ञाससे, जिज्ञासेते, जिज्ञासद्वे, जिज्ञासे, जिज्ञासावहे, जिज्ञासामहे इति रूपाणि, लट् रूपाणि भवन्ति। यतोदाहरणं वाक्यानि परिवर्तयत। बालकः सन्देशं पठितुम् इच्छति, बालकः सन्देशं पिपठिषति। ते सेवां कर्तुम् इच्छन्ति, ते सेवां चिकीर्षन्ति, सेवां चिकीर्षन्ति, शिषेवन्ते भवति किल, सेवा सेवते आत्मनेपदी, अतः आत्मनेपदी रूपमेव भवति। शिषेवन्ते इति भवति, ते बहुवचनम् इति कारणात् ये सर्वं कष्टं। भवन्तः किं कुर्वन्तु, एकवारं पठित्वा अहमेव वदामि, कष्टं भवति एव। ते शिषेवन्ते, कति जनाः जानन्ति शिषेवन्ते इति? न जानन्ति एव, अस्माभिः अभ्यासः करणीयः एव। इदानीम् अवगच्छन्तु, नूतनं परीक्षा मध्ये एतानि विहाय अन्य नूतन विषयं किमपि न पृच्छन्ति इति अहं चिन्तयामि। पृच्छन्ति इति वाक्यं भिन्नं भवितुम् अर्हति, किन्तु अत्र सन् रूपं यत् अत्र वयम् अत्र बोधितं तदेव पृच्छन्ति। नूतन किमपि एक धातुम् आनीय तस्य सन् रूपं लिखतु इति वदामः चेत् कष्टाय भवति। भवन्तः किमपि तत्र कर्तुम् इच्छन्ति, चिकीर्षन्ति किल, ते सेवां चिकीर्षन्ति इत्युक्ते कर्तुम् इच्छन्ति। न सेवां कर्तुम् इच्छन्ति, सेवा एव अत्र प्राधान्यं। सः दन्तधावनं कर्तुं न इच्छति। अतः एव सेव धातु तत्र एव संयोजनीयम्। अस्तु, भवन्तः किमपि वक्तुम् इच्छन्ति किम्? भवन्तः किमपि विवक्षन्ति किम्? अहमेव पठामि। त्वं स्वादुफलं खादितुम् इच्छसि खलु? त्वं स्वादुफलं
चिकादिशसि खलु वयं विश्वं जेतुम् इच्छामः वयं विश्वं जिगीषामः यूयम् उत्तरं ज्ञातुम् इच्छत यूयम् उत्तरं जिज्ञासद्वे के योद्धुम् इच्छन्ति के योद्धुम् युत्सन्ते अर्जुनः ऐश्वरं रूपं द्रष्टुम् इच्छति अर्जुनः ऐश्वरं रूपं दिदृक्षते अहं जलं पातुम् इच्छामि अहं जलं पिपासामि वयं 100 वर्षाणि जीवितुम् इच्छामः वयं 100 वर्षाणि जिजीविषामः अस्तु किमपि सन्देहः अस्ति वा इति अहं न पृच्छामि कारणम् एतत् सर्वं पदनिर्माणं कष्टम् इति अहं जानामि मा पृच्छतु मा पृच्छतु पृच्छामि किन्तु महोदय अत्र एकः सन्देहः अस्ति महोदय वदतु भगिनि खादितुम् इच्छामि इति तत्र पुनः वक्तुं शक्नोति वा जिखाद वा अथवा जिगाद इति मया न श्रुतं स्पष्टतया कुत्र खादितुम् इच्छामि इति चिकादिशसि चिकादिशसि आचार्य चिखा एव जिगा इति मया श्रुतम् अस्तु महोदय इदानीं स्पष्टम् अस्तु महोदय अस्तु धन्यवादः द्वित्वं भवति तदा अभ्यासमध्ये पुनः अत्र पश्यतु जेतुं जी एव किल आं महोदय जी डबलिङ्ग् भवति किन्तु अत्र गकारः आगच्छति सर्वं सूत्राणि सन्ति अस्तु महोदय किन्तु पट् धातु मध्ये पिपट अत्र किमपि अन्य पकार एव श्रूयते द्विवारम् अत्र द्विवारं चकारः न श्रूयते एकवारं चकारः अनन्तरं जिकारः अनन्तरं विवक्षन्ति वकारः द्विवारं श्रूयते एतत् सर्वं किञ्चित् दिदृक्ष दकारः द्विवारं श्रूयते कुत्रचित् अभ्यासमध्ये समानं भवति कुत्रचित् तत्रापि एकः परिष्कारः भवति अथवा आदेशः भवति अतः सर्वं ज्ञादातु जिज्ञासते अन्ये किमपि अस्ति वा अग्रे गच्छामः वा मुमुक्षुः मुच्च अत्र मकारः द्विवारं श्रूयते कुत्रचित् द्विवारम् अभ्यासः अपि समानः भवति कुत्रचित् तत्र टिङ्करिङ्ग् भवति मुमुक्षुः दिदृक्षुः एतादृशानां प्रयोगे कर्मपदात् द्वितीयविभक्तिः भवति यथा जलं पिपासुः बालः तिष्ठति प्रियं चिकीर्षवः जनाः स्तुवन्ति अत्र कर्मपदं भवति अत्र किमर्थम् एतत् दत्तम् इत्युक्ते जलं पिपासुः बालकः जलं पिपासुः सामान्यतया बालकः पायसं पिपासुः भवति पायसं पातुम् इच्छति किन्तु तत्र बालकः पायसस्य पिपासुः इति दोषेण न लिखन्तु बालकः पायसं पिपासुः तत्र कर्मपदं भवति षष्ठी न भवति संस्कृतं जिज्ञासवः संस्कृतस्य जिज्ञासवः इत्युक्ते दोषः कर्मपदं संस्कृतं जिज्ञासवः युद्धं चिकीर्षुः युद्धस्य सामान्यतया तत् षष्ठीरूपं कदाचित् शुद्धम् इति भाति षष्ठीरूपं शुद्धं नास्ति अत्र कर्मपदं भवति अतः द्वितीयविभक्ति एव युद्धं चिकीर्षुः आवरणे सूचिते अर्थे सन्नन्तं रिक्तस्थाने लिखत योद्धुम् इच्छवः एतत् सुलभमेव कोऽपि वदति वा युत्सवः पाण्डवाः समागताः द्रष्टुम् इच्छवे दिदृक्षवे
विश्वरूपं दिदृक्षवे अर्जुनाय भगवान् दिव्यं चक्षुः अददात्। अनन्तरं कर्तुम् इच्छून् चिकीर्षून् चिकीर्षून् कृ धातु पुनः अत्र यदा अभ्यासः डब्लिङ्ग् भवति तत्र ककार एक चकारः ककार किकीर्षून् न भवति चिकीर्षून् भवति। अहं धार्तराष्ट्रस्य प्रियं चिकीर्षून् निरीक्षे। अनन्तरं मोक्तुम् इच्छुभिः मुमुक्षुभिः परिचितपदं मुमुक्षुभिः पूर्वजैः यथा कृतं तथा कुरु। अनन्तरं जेतुम् इच्छूनां षष्ठी बहुवचनं जिगीषुः इति पदं जानीमः चेत् तदनन्तरं जिगीषूणां गुरुः गुरूणां जिगीषुः जिगीषूणाम् अहं जिगीषूणां नीतिः अस्मि। अनन्तरम् उदाहरणं दृष्ट्वा त्रीणि वाक्यानि रचयत। सः पाठं पठितुम् इच्छति, सः पाठं पिपठिष्यति, सः अत्र दोषः अस्ति, सः पाठं पिपठिषुः अस्ति। मम पुस्तके उट्टङ्कनदोषः अस्ति, भवतः पुस्तके अस्ति वा? मम पुस्तके सः पाठं पिपठिषुः अस्ति। मम पुस्तके पिपाटिषुः इति अस्ति, तद् अशुद्धरूपं। पिपठिषुः एव शुद्धं। नूतनपुस्तके पिपठिषुः इति अस्ति वा? न, मम पुस्तके पिपाटिषुः अस्ति एव। अस्तु, अत्र पिपठिषुः, सः पिपठिषुः। अनन्तरं तस्य पाठस्य पिपठिषा, पिपठिष एव धातु किल, पिपठिष पिपठिषा पिपठिषुः पुस्तके अपि दत्तम् अस्ति, किन्तु अत्र मुद्रणदोषः कृतः। ते भवन्तः कृपया करेक्ट् कुर्वन्तु। तस्य पाठस्य पिपठिषा अस्ति, ते संस्कृतकार्यं कर्तुम् इच्छन्ति। चिकीर्षन्ति, ते संस्कृतकार्यं चिकीर्षन्ति। अहं गणितं पठितुम् इच्छामि, अहं गणितं पिपठिष्यामि, अहं गणितं पिपठिषुः अस्मि, मम गणितस्य पिपठिषा अस्ति इति वाक्यत्रयम्। एकः लकारे भवतु, अन्य उ प्रत्ययं योजयित्वा भवतु, अन्य स्त्रीलिङ्गे ताप् योजयित्वा भवतु। सेकेंड एग्जांपल अपि, द्वितीय एग्जांपल अपि चिकीर्षवः चिकीर्षवः ते संस्कृतकार्यं चिकीर्षवः सन्ति, ते अस्ति किल बहुवचनम्, अतः चिकीर्षवः चिकीर्षा, तेषां संस्कृतकार्यस्य चिकीर्षा अस्ति तदेव शुद्धम्। इदानीम् एकवारं तद् पठामि। ते संस्कृतकार्यं कर्तुम् इच्छन्ति, ते संस्कृतं कार्यं चिकीर्षन्ति, शुद्धं। ते संस्कृतकार्यं चिकीर्षवः, कारणं ते अस्ति इति कारणात् अत्र बहुवचनरूपं। तेषां संस्कृतकार्यस्य चिकीर्षा अस्ति। इदानीं तृतीयं पश्यामः। यूयं विश्वं जेतुम् इच्छत किम्? मध्यमपुरुषे यूयं विश्वं जिगीषथ। महोदय, अत्र तेषां संस्कृतकार्यस्य चिकीर्षा अस्ति, अशुद्धं वा? तेषां संस्कृतकार्यस्य चिकीर्षा अस्ति, शुद्धमेव। अस्तु महोदय। मया किमपि दोषेण उक्तं वा? न महोदय, तेषां संस्कृतकार्ये चिकीर्षा अस्ति, तत् अशुद्धं खलु?
संस्कृतकार्यस्य चिकीर्षा अस्ति। अस्तु षष्ठी विभक्ति आम् आम् अत्र अस्ति। धन्यवादः। अनन्तरं यूयं विश्वं जिगीषथ। यूयं विश्वं जिगीषवः स्त। युष्माकं विश्वस्य जिगीषा अस्ति। अहम् उक्तवान्, भवन्तः अनन्तरं लिखन्तु। वयं सत्यं वक्तुम् इच्छामः। वयं सत्यं विवक्षामः, वक्तुम् इच्छामः। अत्र वच् धातु, वद् धातु न वच् धातु। विवक्षामः वच् धातुतः वचनं भवति। वयं सत्यं विवक्षन्तः स्मः। अस्माकं सत्यस्य विवक्षा अस्ति। कोष्ठके स्थितेन पदेन उचित विभक्त्यन्तेन वाक्यं पूरयथ। महोदय, एतत् पिपठिषा, जिगीषा, अनन्तरं तादृशं तत्सर्वं प्रथमम् एकवचने एव सर्वदा भवति किल। तत्र इदानीं पश्यन्तु, पिपठिष ते पाठं पिपठिषन्ति। ते तद् क्रियापदम् इति कारणात् ते बहुवचने अस्ति इति कारणात् पिपठिषन्ति। अनन्तरं ते पाठं पिपठिषवः, तादृशं पिपठिषुः, तत् पिपठिषवः आगच्छति सन्ति। परं तेषां पाठस्य पिपठिषा अस्ति एव वक्तव्यं किल। पिपठिषा कारणं पठितुम् इच्छा अस्ति, तदेव भवितुम् अर्हति किल। अन्य किं भवितुम् अर्हति? पिपठिषा इत्युक्ते अर्थः कः? पठितुम् इच्छा। अस्तु अस्तु अस्तु। तत्र तद् चिकीर्षा इत्युक्ते अर्थः कः? कर्तुम् इच्छा। कर्तुम् इच्छा भवति किल। अव्ययं किमपि नास्ति भगिनि। परं प्राप्तवन्तः किल। अवगच्छामि महोदय। इदानीं पठितुं लेखितुं सर्वम् अव्ययं किल। पठित्वा पठितुं सर्वम् अव्ययं भवितुम् अर्हति किल। अस्तु, तुमुन् अव्ययम् अस्तु। तस्मात् कारणात् एतदपि अव्ययम् इति स्वीकरोमि। न अत्र टाप् अव्ययम् इति कुत्र लिखितमस्ति? उक्तमस्ति पिपठिषा, पठितुम् इच्छा। न एतत् अस्तु। पिपठिषा बहु कन्फ्यूस् न करोतु। एकः भावः, पठितुम् इच्छा अस्ति, तत्र पुनः इच्छा एतद् अव्ययम् इति वदति वा? पठितुम् इच्छा अस्ति, पिपठिषा अस्ति, कुत्र भेदः अस्ति? किमर्थम् इच्छा अव्ययं नास्ति किन्तु पिपठिषा अव्ययं किमर्थम्? अस्तु अस्तु। पिपठिषा महोदय इत्युक्ते तत्र पदवत् भवति चेदपि तत्र एकवचनमेव भगिनी, स्त्रीलिङ्ग एव। टाप् योजितं चेत् स्त्री प्रत्यय एव। किन्तु एकवचनमेव सर्वदा स्वीकरोति वा? एकवचनमेव सर्वदा स्वीकरोति वा? भवती एकवाक्यं वदतु, रचयित्वा अनन्तरं वदतु। अन्य द्विवचनं वा किमपि भवति वा इति पश्यतु। वाक्ये सर्वं थियरिटिकल भवितुं न अर्हति किल. आसै इरिक्किरதுன்னு சொல்லலாம். ओ अस्तु, तादृशम्। अत्र किमर्थम् इत्युक्ते तत्र पूर्वमेव षष्ठी भवति इति कारणात् तत्र परिवर्तनं न भवति। तद् सिन्टाक्स्। ओ अस्तु अस्तु, तद् सिन्टाक्स् विषयः। अन्य तुमुन् तादृशं नास्ति। ओ अस्तु अस्तु। अनन्तरं महोदय अत्र एग्जाम्पल् 4 वयं सत्यं विवक्षवः स्मः। वयं सत्यं विवक्षामः प्रथमवाक्ये। द्वितीयवाक्ये वयं सत्यं विवक्षवः स्मः भवितुम् अर्हति खलु। विवक्षन्ते कथं भवति? तत्र विवक्षन्त कथं भवति इत्युक्ते विवक्षुः
एकवचने विवक्षः बहुवचने भवति खलु? अस्तु उ प्रत्ययं योजयति चेत् एतद् विवक्षवः भवति। अस्तु गुरु गुरु गुरवः भवति वत् भवति खलु? किन्तु वयं सत्यं विवक्षवः स्मः। किन्तु अत्र विवक्षन्त इक्तवतु बहुवचनम्। अस्तु महोदय, अस्तु पठितवान् पठितवन्तः वयं गतवन्तः स्मः। अतः एतत् वाक्यमपि शुद्धमेव। अस्तु महोदय, धन्यवादः। तवतु प्रत्यय बहुवचने एतत् वयं सत्यं विवक्षन्तः स्मः। अस्तु धन्यवादः। अस्तु इदानीं उ प्रत्ययं योजयति चेत् विवक्षुः विवक्षवः स्मः। अस्तु अस्तु शुद्धमेव विवक्षवः स्मः। अनन्तरं भवन्तः इदानीम् अवगतवन्तः इति अहं चिन्तयामि। बहु उत्तममेव। इदानीं पूरयामः। इतोपि 15 निमिषाः सन्ति। छात्रः जिज्ञासया पठति। पूर्वम् एतत् दत्तम् अस्ति। अत्र जिजीविषा जिजीविषा युषा दिदृक्षा पिपटिषा बुभुक्षा जिगीषा जेतुमिच्छा लिप्सा लब्धुं प्राप्तुमिच्छा लब्धुमिच्छा। कृषिवलाः उत्तम फलस्य लिप्सया कृषिं कुर्वन्ति। अनन्तरम् अर्जुनस्य सत्यां कृष्णः विश्वरूपं दर्शितवान्। सत्यां किं सूचयति? सप्तमी एकवचनं सूचयति। अतः अत्रापि सप्तमी एकवचनम् आवश्यकम्। दिदृक्षायाम् अर्जुनस्य दिदृक्षायां सत्यां कृष्णः विश्वरूपं दर्शितवान्। कौरवाः पाण्डवाः च कुरुक्षेत्रम् आगताः। युत्सया आगताः। सैनिकाः युध्यन्ते। जिगीषया युध्यन्ते। जेतुमिच्छया जिगीषया युध्यन्ते। छात्राणां ज्ञात्वा आचार्य नितरां तुष्टः। किं ज्ञात्वा? पिपटिषां द्वितीयाविभक्ति आवश्यकं। तदा कदाचित् किं प्रश्नं पृच्छामः चेत् उत्तरं मिलति एव। ते बुभुक्षायाः शमनाय खादन्ति। अहमेव उक्तवान्। ते बुभुक्षायाः शमनाय खादन्ति। अनन्तरं सर्वे एव कार्यं कुर्वन्ति। जिजीविषायै जीवितुमेव जिजीविषायै। कारणम् एतत् स्त्रीलिङ्गपदम् इति कारणात् जिजीविषायै एव कार्यं कुर्वन्ति। अत्र सर्वं स्त्रीलिङ्गरूपाणि भवन्ति। पश्यतु। अतः अत्र एतत् सर्वम् अव्ययम् इति वक्तुं न शक्नुमः। रूपाणि मिलन्ति किल। अतः निर्दिष्टानां शब्दानां सूचित विभक्ति रूपाणि लिखत। पिपासुः पिपासोः पिपासोः पिपासूनां षष्ठी रूपं। जिज्ञासा तृतीया रूपं। कोऽपि वदति वा? सीता शब्दं जानाति चेत् पर्याप्तं। तावदेव। जिज्ञासाभिः रमा शब्दः रमा अथवा सीता शब्दः यत्किमपि वयं जानीमः तत् पर्याप्तम्। अनन्तरं पिपटिषुः गुरुशब्दवत्। अत्र चतुर्थी। गुरुः गुरवे पिपटिषवे पिपटिषुभ्यः। उत्तमम्। अनन्तरं चिकीर्षुः प्रथमा एव। युत्सुः द्वितीया। युयुत्सून्। गुरुं गुरु गुरून्। गुरु शब्दं जानीमः चेत् पर्याप्तम्।
जिजीविषुः तत्र पञ्चमी गुरोः जिजीविषोः जिजीविषुभ्यः उत्तमम्। अत्र एक चाटु श्लोकः अस्ति। प्रवर्तनार्थमारम्भे मध्ये तु औषध हेतवे बहुमानार्थमन्ते च जिगीषन्ति चिकित्सकाः। अत्र वैद्याः न सन्ति किल, वैद्याः सन्ति चेत् कुप्यन्ति। वैद्याः चिकित्सायाः आरम्भं कर्तुम् आदौ धनम् अपेक्षन्ते, चिकित्सायाः मध्ये औषधस्य हेतोः धनम् अपहर्तुम् इच्छन्ति। चिकित्सा यदा समाप्ता भवति तदा तु बहुमानार्थं पुनः धनम् अपहर्तुम् इच्छन्ति। एवं च वैद्याः सर्वदा अपि रोगिणां धनम् अपहर्तुम् एव इच्छन्ति। इदानीं यद् कार्पोरेट् हास्पिटल् मध्ये गच्छामः चेत् सः दिवङ्गतः चेत् अपि बहु धनम् अपेक्षां कुर्वन्ति अथवा स्वीकुर्वन्ति। अस्मिन् श्लोके सन्नन्तं पदं किम् इति जानीत। अत्र एक सन्नन्तं पदम् अस्ति, कोऽपि वदति वा? जिगीर्षति जिगीषन्ति। अस्तु, इदानीं समाप्तः सन् पाठः। अनन्तरम् अहं सूत्राणि अपि लिखित्वा अत्र प्रेषितवान्। भवन्तः एकवारं पश्यन्तु, एतदहं प्रेषितवान्। अत्र एकैक धातोः कर्मणः समानकर्तृकादिच्छायां वा इच्छार्थे एतद् इषि एव इषि कर्मणो कर्तुम् इच्छति चिकीर्षति, हर्तुम् इच्छति जिहीर्षति, सर्वं द्वितीया स्वीकरोति इत्यत्र। संयङ्ङोः द्वितीयस्य धातोः अनुवृत्ति धातोः अनभ्यासस्य द्वित्वं भवति। पूर्वमेव अभ्यासः द्वित्वं जातं चेत् न भवति, अथवा अनभ्यास इदानीमेव पट् पपट् इति भवति किल, पिपठिष्यति सर्वम्। अतः तद् एकसूत्रं। पिपक्षति पिपतिषति। अनन्तरम् अन्य एक किं सूत्रं, पूर्वोऽभ्यासः। पूर्वं यत् अस्ति तद् अभ्याससंज्ञां प्राप्नोति। पूर्वोऽभ्यासः पठ पठ इति भवति चेत् पूर्वपठ अथवा पट् तद् अभ्याससंज्ञां प्राप्नोति। हलादिः शेषः न शेषः, अत्र उत्तङ्गदोषः अस्ति। हलादि शेषः। इदानीं हल् द्वयम् अभ्यासे अभ्यासे हल् द्वयम् अस्ति चेत् पूर्व हल् एव तिष्ठति, अन्य हल् सर्वं लोपः भवति। अतः एव पट् पट् मध्ये इप् इट् द्वयम् अस्ति, पूर्वपकार एव तिष्ठति, पर टकारः लोपः भवति। अतः हलादि एक आदि हल् एव शेषः अथवा अवशिष्टः, अन्य सर्वं लोपः इति सूत्रं वदति। अनन्तरं ह्रस्वः। यदा अभ्यासमध्ये दीर्घः अस्ति चेत् तस्य ह्रस्वः भवति, अङ्गस्य अभ्यासस्य ह्रस्वः भवति। अनन्तरं संयतः। सनि परतः अकारस्य स्थाने इकारादेशः भवति। अकारान्तस्य सर्वम् अभ्यासस्य विषये। सन् अ इ इत् अनुवृत्ति इत् अभ्यासस्य अङ्गस्य अभ्यासस्य वा अङ्गस्य। अस्तु, किं वदति इत्युक्ते अकारस्य स्थाने इकारः भवति, तेन कारणेनैव प पि अभवत्। प पट् पट् एव पट् पट् प अभवत्, कारणं द्वितीय लोपः जातः, व्यञ्जनं हल्। पुनः अकारस्थाने इकारादेशः इति कारणेन पि आगतं, पिपक्षति। आर्धधातुकस्य इड् वलादेः तद् बहुवारं दृष्टवन्तः। आर्धधातुकप्रत्ययः भवति चेत्
धातुः सेट् भवति चेत् तत्र इडागमः भवति। आदेश प्रत्ययोः आदेश इन् कोः अपदान्तस्य सः मूर्धन्यः। इदानीं सकारस्य स्थाने शकारः भवति। सकारस्य स्थाने शकारादेशः कदा भवति चेत् पूर्वम् इन् भवति चेत् इन् इत्युक्ते इन् प्रत्याहारः। नकारः परेण नकारेण ऐ उन् ऋलिक् एवोङ् अयौ चयवरट् लन् तावत् पर्यन्तम् इकारात् आरभ्य तावत् पर्यन्तम् एक पूर्वम् अक्षरं भवति चेत् कुत्र सकारात् पूर्वम् अथवा किमपि क वर्ग अक्षरम् इन् कोः इन् क वर्ग भवति चेत् अत्र सकारः षकारः भवति। अतः एव सर्वत्र वयं पश्यामः चेत् श श श्रूयते। यद्यपि सन् किन्तु षन् इव दृश्यते। आदेश कुत्र भवति यदा सर्वदा इति न, यदा सकारः आदेशकारणात् अत्र उक्तम् अस्ति चेत् उपदेशात् तत्र एव सकार मूर्धन्यः भवति। मूर्धन्यः सकार मूर्धन्यः शकारः मूर्धन्यः भवति। इन् क वर्गाभ्याम् उत्तरस्य आदेशः एकः सकारः, सः सकारः षकारः भवति। सनाद्यन्ताः धातवः एतत् सूत्रं धातुसंज्ञां ददाति। सनाद्यन्त यत् मिलति तद् धातुः इति वदति पाणिनि। अतो लोपः तद् वयं पूर्वमपि दृष्टवन्तः। अकारस्य लोपः भवति, कारणं गुणकार्यं न भवतु इति कारणात् अकारस्य लोपः भवति। अनन्तरम् आ प्रत्ययात् स्त्रीलिङ्गे भवति चेत् तत्र आ प्रत्ययं योजयतु, तदनन्तरं ताप् योजयतु। तदेव अत्र उक्तमस्ति। बुभुक्षा पिपटिषा पिपासा सर्वम् एतेन कारणेन। आ अपि एक कृत् प्रत्ययः, उ एक कृत् प्रत्ययः, आ एक कृत् प्रत्ययः। पूर्ववत् सनः तदेव यदा पूर्वं परस्मैपदी परेपि परस्मैपदी, पूर्वम् आत्मनेपदी परे सन् परे अपि आत्मनेपदी एतत् सूत्रम्। अनन्तरं ञा श्रु स्मृ दृ एतेषां धातूनाम् एकः अपवादः। यद्यपि ञा परस्मैपदी अस्ति, श्रु परस्मैपदी अस्ति, स्मृ परस्मैपदी, दृश्य परस्मैपदी, किन्तु सन् योजयामः तदनन्तरम् आत्मनेपदी भवति। आत्मनेपदम् इति अनुवर्तनमस्ति। अनन्तरं कर्तरि अनुपूर्वात् सन्नन्तात् ञा धातोः आत्मनेपदं न भवति। एतद् अपवादस्य अपवादः। पूर्वम् अस्मिन् सूत्रे किम् उक्तमस्ति? यदा ञा भवति चेत् तत्र आत्मनेपदम् इति उक्तमस्ति, किन्तु अनुपूर्वक ञा भवति चेत् अत्र परस्मैपदम् आत्मनेपदं न भवति इति वदति। अनुपूर्वात् सन्नन्तात् ञा धातोः, अतः एक अपवादस्य अपवादः। तद् पाणिनिशैली। अनु भवति ञा धातोः आत्मनेपदी रूपं भवति सन् योजयामः चेत्, किन्तु अनु उपसर्ग भवति चेत् तत्र आत्मनेपदी रूपं न भवति, सन् योजनात् परमपि परस्मैपदी एव भवति। अनन्तरं प्रति आङ् इत्येषां पूर्वात् सन्नन्त श्रु पुनः एकः अपवादः। श्रु वयं पूर्वं किम् उक्तवन्तः? आत्मनेपदम् इति उक्तवन्तः सन् योजयामः चेत्। इदानीं प्रति आङ् इति उपसर्ग भवति चेत् पुनः अत्र परस्मैपदी रूपम् एव भवति, आत्मनेपदी न भवति। केवलं प्रति आङ् श्रु धातोः, किन्तु ञा धातोः अन्य एक उपसर्गः, अत्र अन्य भिन्न उपसर्गः प्रति आङ् भवति चेत् अतः प्रति शुश्रूषति, आशुश्रूषति आङ्। कर्तरि शप्, कर्तरि प्रयोगे शप् योजयामः, तद् अपि वयं दृष्टवन्तः। शप् मध्ये आ एव तिष्ठति। तदपि अत्र सार्वधातुक गणः भवति। एकविषयः तत्र लकारविषये सार्वधातुक मध्ये शप् भवति। अनन्तरं गण मध्ये किं भवति? यद्यपि शप् पुनः शप् आदेशः भवति,
प्रथमगणे शप् भवति, द्वितीयगणे शप् लोपः भवति, तृतीयगणे शप् श्लू इति एकः आदेशः भवति, अतः उ आदेशः भवति। तेन कारणेनैव करोति भवति, उ इति कारणात्, जानाति इति भवति, अनन्तरम् अस्ति इति भवति, शप् लोपः भवति इति दशगणेषु किं किं शप् आदेशः अपि सः पाणिनिः उक्तवान् अस्ति। कर्तृवाचिनि सार्वधातुके परतः धातोः शप् प्रत्ययः भवति। सार्वधातुके सर्वं शप् सर्वं सार्वधातुकविषये, आर्धधातुके शप् न भवति एव। अनन्तरं तिङ् शिङ् सर्वं पूर्वम् अहम् उक्तवान् एव, तिङ् षित् सार्वधातुकम्। इदानीं भवन्तः सर्वं द्रष्टुं शक्नुवन्ति, अतः एव सर्वम् अत्र प्रेषितवान्। अनन्तरम् अत्र संख्या अपि दत्ता अस्ति, अनन्तरम् अत्र भवन्तः नेट् मध्ये अपि द्रष्टुं शक्नुवन्ति। अतो गुणे यदा अपु पदान्तात् न प्रातिपदिकस्तरे अकारः परे एक गुण अक्षरं भवति चेत् पररूपम् एकादेशः भवति। आ प्लस् आ भवति चेत् आ एक गुण अक्षरम्, अत्र गुण अक्षरत्रयं भवति, आ ए ओ। आ परे ह्रस्व अथो ह्रस्व अकारात् परे एक आ भवति चेत् तद् अपदान्ते, तत्र सवर्णदीर्घसन्धिः न भवति। तत्र आ प्लस् आ पररूपं गुण एव आ एव भवति। आ प्लस् गुण ए गुण अक्षरम्, आ प्लस् ए भवति चेत् ए एव भवति, अत्र वृद्धिः न भवति। आ प्लस् ओ, ओ अपि गुण अक्षरम्, आ प्लस् ओ भवति, ओ एव भवति, वृद्धिः न भवति। एतद् अथो गुणे इति सूत्रम्। किन्तु पदान्ते तत्र सवर्ण दीर्घसन्धिः भवति, अथवा गुणसन्धिः भवति, अथवा वृद्धिसन्धिः भवति, सर्वं भवति। अस्तु, समाप्तः। अग्रिमसप्ताहे वयम् अग्रिमपाठं पठामः। अग्रिमपाठः कः? कारकम्। कारकम्, अस्तु, कारकं स्वीकुर्मः। इदानीं किमपि सन्देहः अस्ति चेत् पृच्छतु, कृपया पुनः पुनः पठन्तु। अनन्तरं पुस्तके यावत् दत्तं तावत् पर्याप्तं परीक्षानिमित्तं, किन्तु ज्ञानार्थं यत् सर्वम् एकवारं कृपया पठन्तु। महोदय, मम एकः सन्देहः अस्ति महोदय, वदामि वा? वदतु। विवक्षा इव तत् वक्तुम् इच्छामि, तदिव अपेक्षा अपि संरूपं चेत् तस्य धातुः कः इति मया स्पष्टतया न अवगतं महोदय। भवान् उक्तवान् वा, मया मिस् कृतं वा इति न जानामि। कस्य अपेक्षा? अपेक्षा सन्नन्त वा? नो, अहं पृच्छन्ती अस्मि इदानीं। न न न, अपेक्षा सन्नन्त इति नास्ति। अस्तु महोदय, अस्तु अस्तु। अन्ये किमपि सन्देहः नास्ति चेत् वयं शान्तिमन्त्रं वदामः। एकवादनम् अभवत्। शान्तिमन्त्रं वदतु भगिनि। आं महोदय। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ओम शांति शांति शांतिः। हरिः ओम। श्री गुरुभ्यो नमः। हरिः ओम।